ओम चंद्रमसे स्वाहा इदं चंद्रमसे नमः। ओम मंगलाय स्वाहा इदं मंगलाय नमः। ओम बुद्धाय स्वाहा इदं बुद्धाय नमः। ओम बृहस्पति स्वाहा इदं स्वाहा इदं शनि नमः। ओम राहवे स्वाहा इदं राहवे नमः। ओम केतवे स्वाहा इदं केतवे नमः। ओम वरुणाय स्वाहा इदं वरुणाय नमः। ओम इंद्रादि दश दिक्पाल नवग्रह देवताभ्य स्वाहा इदं तेभ्ये नमः। ओम ग्राम देवताभ्य स्वाहा इदं तेभ्ये नमः। ओम कुल देवताभ्य स्वाहा इदं तेभ्ये नमः। ओम सर्वेभ्यो देवेभ्यो नमः स्वाहा। अब ओम ह्रीं क्लीं चामुण्डाय विच्चे स्वाहा। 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 ओम अम्बे अम्बिके अम्बालिके नमो नमः कसर सूत्रिकां कपिलवासिनीं स्वाहा। ओम अम्बे अम्बिके अम्बालिके नमो नमः कसर सूत्रिकां कपिलवासिनीं स्वाहा। ओम अम्बे अम्बिके अम्बालिके नमो नमः कसर सूत्रिकां कपिलवासिनीं स्वाहा। ओम सर्वमंगल मंगले शिवे सर्व साधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्তুते स्वाहा। ओम सर्वमंगल मंगले शिवे सर्व साधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्তুते स्वाहा। ओम सर्वमंगल मंगले शिवे सर्व साधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्তুते स्वाहा। ओम सर्वमंगल साधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्তুते स्वाहा। स्वाहा।